चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषारहम् अश्वपूर्वां रसमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषां कामोषां हिरण्यप्राकारां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्ती श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां मां वृणे आदित्यवर्णे तपसोऽभिजातो वनस्पतिस्तव वृक्षोऽथ तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उभयितुमां देव सखः कीर्तिष्टमदिनासः प्रादुर्भूतोऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुक्षुतिपिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमदवृद्धिं च सम्भान्नमे गन्धद्वारान्दुरादर्शां नित्यपुष्टां गरीषणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः कामनागोतिं वातः सत्यमशीमहि पशूनां रूपमन्नश्च मयि श्रीश्रयतां यशः कर्तमेन प्रजा भूता मयि सम्भव कर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तः स्निग्धानि चित्तीतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां यत्करिणीं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतङ्गावो दास्योऽश्वां विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ पवमानः सुभज्जनः पवित्रेण विसर्जनि यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्वायवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीप्यते अग्ने क्रत्वा क्रतु